श्रीमन्महागणाधिपतये नमः। श्रीगुरुभ्यो नमः। श्रीसरस्वत्यै नमः। हरिः ओम्। अस्य श्रीविश्वावसु नाम संवत्सरस्य उत्तरायणे शिशिरऋतौ फाल्गुणमासे कृष्णपक्षे अद्य एकादश्यां तिथौ वासराद्वासरस्तु भानुवासरे अधिदिवसनक्षत्रे श्रवणानक्षत्रे महानक्षत्रे पूर्वाभाद्रपदा नक्षत्रे मीनस्थिते श्रीसूर्ये मकरस्थिते चन्द्रे मिथुनस्थिते देवगुरौ मीनस्थिते शनेषु शेषेषु गृहेषु यथा यथा स्थानानि तत्सु परिघनामयोगे कौलवनामकरणे एवं गुणविशेषणविशिष्टायां शुभतिथौ तिथेश्च श्रियमाप्नोति वारदायुष्यवर्धनं नक्षत्राधरते पापं योगाद्रोगनिवारणं करणात् कार्यसिद्धिं च पञ्चाङ्गफलमुत्तमम् इत्येतानि स्मरन् नित्यं गङ्गास्नानफलं लभेत। शुभं ब्रूयात्। लोकाः समस्ताः सुखिनो भवन्तु। सर्वे जनाः सुखिनो भवन्तु। श्रीकृष्णार्पणमस्तु। हरिः ओम्। स्वस्ति।